श्रीगुरुभ्यो नमः हरिः ॐ हिरण्यवन्नां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वाम् रथमद्यां हस्तिनादप्रबोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारामाध्वां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्नां तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नस्य तां त्वां वृणेम् आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुदमे गृहात् गन्धद्वारां नित्यपुष्टां करीषिणीम् ईश्वरी गुं सर्वभूतानां तामिहोपह्वये स्त्रियं मनसः काममाकोतिं वाचः सत्यमसीमहि कसूनागुं रूपमन् नस्य मयि स्त्री श्रियतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यः करिणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहा आर्द्राम् पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान्विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशरश्चञ्च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विसृताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेविदेवता पद्मासने पद्मभूरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनधायि महाधने धनं मे जुषतां देवी सर्वकामार्धसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यस्वाजाविगोरधं प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीसानां सूर्याभां श्रियमीश्वरीम् चन्द्रसूर्याग्निवन्नाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेयसोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यन्न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु दे विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विशोजहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोऽनुकूले त्वत्पादपद्मं मयि या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणकचितैर्स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुश उपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्रयम्बिके देवी नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्नी च धीमहे तन्नो लक्ष्मीः प्रचोदयात्